अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः विद्युतप्रभो वृन्नकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः विद्युतप्रभो वृन्नकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः विद्युतप्रभो वृन्नकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः विद्युतप्रभो वृन्नकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं
लभते नात्र संशयः। योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः। विद्युत्प्रभो व्रण्णकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तायतेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः। रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः। नमान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः। विद्युत्प्रभो व्रण्णकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तायतेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः। रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः। नमान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः। विद्युत्प्रभो व्रण्णकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तायतेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः। रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः। नमान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगणाशनः। विद्युत्प्रभो व्रण्णकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तायतेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः। रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः। नमान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति।
धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्दरो गणाशनः विद्युतप्रभो व्रण्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्दरो गणाशनः विद्युतप्रभो व्रण्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्दरो गणाशनः विद्युतप्रभो व्रण्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मा बबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहणायकः नमानीतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवम् इति श्रीस्कन्दपुराणे श्री अंगारकस्तोत्रम् सम्पूर्णम्।